आगच्छतु उपविशामः। किं भो बहुदिनानन्तरं भगिनी स्मरणे आगतवती वा? IT ऑफिसर् पूर्वं भवान् किं किम् आसीत् इति स्मरति वा? अस्माकं मातापितरयोः पुत्रः, मम अनुजः। भगिनी किमर्थं कोपः? अधुना अहम् आगतवान् खलु। कुत्र मम भागिनेयो? ते सर्वदा प्रकोष्ठे एव भवन्ति। तत्र सङ्गणके वा दूरवाण्यां वा क्रीडां कृत्वा भवन्ति। अहम् आह्वयामि। जिनूत्, खुशी, अत्र आगच्छतु। मातुलः आगतवान्। खुशी, जिनूत्, भवन्तमेव आह्वयामि खलु, आगच्छन्तु। भगिनी चिन्ता नास्ति, अहमेव तत्र गत्वा पश्यामि। खुशी जिनतु। नमस्ते वत्सौ, कथं स्तः भवन्तौ? किं करोति भवान्? अरे एकवारं पश्यतु। पठनं कथं वर्तते? सम्यक्। सर्वे अतः आगच्छन्तु, खादामः। माता आह्वयति, गच्छामः। आगच्छन्तु भो। भवती अपि खादतु। अहम् अनन्तरं खादामि। खुशी, खुशी, दूरवाणी समीपे स्थापयतु। मास्तु। भवन्तमेव वदामि। दूरवाणी समीपे स्थापयतु। दूरवाणीं विना भोजनमपि न खादामि। पश्यतु भ्राता, एते कथं कुरुतः इति। एतादृशं चेत् अहं कथम् एते अग्रे नयामि? सर्वदा दूरवाण्यां वा अथवा सङ्गणके वा समयस्य व्ययः। भवान् एव वदतु। टेक्नालजि इति उक्त्वा एते इंटर्नेशनल विद्यालयः बालकानां जीवनम् आरोग्यं च नाशयति। शारीरिकव्यायामं विना एते सर्वदा दूरवाणीं स्थापयित्वा उपविशति। पठति इति वदामि चेदपि दूरवाणीं स्थापयित्वा तदेव पश्यति। अस्माकं बाल्यकालं तु कथं सुन्दरमासीत् इति भवान् जानाति खलु। भवती पुत्रैः सह रक्षाबन्धनपर्वदिने मम गृहम् आगच्छन्तु। स्वीकुर्वन्तु। भ्राता आगच्छतु, क्रीडामः। अहं न आगच्छामि। भ्रातरौ आगच्छतः उपरि गत्वा क्रीडां क्रीडामः अथवा अन्त्याक्षरी क्रीडां खेलामः। भवन्तः दूरवाणीं विना कथं जीवनं कुर्वन्ति? अस्माकं दिनचर्यां जानन्ति वा? वयं प्रतिदिनं 5:30 उत्तिष्ठावः। अनन्तरं योगाभ्यासं कुर्मः। अनन्तरं स्नानसन्ध्यादिकार्यक्रमाणि समाप्य अल्पाहारं कृत्वा गुरुकुलं गच्छामः। अनन्तरं बहिः गत्वा क्रीडां क्रीडामः। ओ एवं, सम्यक् अस्ति। भवतः दिनचर्या? उत्तिष्ठावः, दूरवाणीं पश्यावः, शयनं कुर्मः, किमपि नास्ति। क्रीडां क्रीडामः। कथमनुजा, भवतः पुत्रः ईदृशाः उत्तमाः जाताः? किन्तु ग्रामीणबालकाः इव अस्ति खलु। एते साङ्केतिकविद्यां किमपि न जानाति वा? अहो, बहु सम्यक् जानन्ति, परन्तु यावदवसरं तावदेव विनियोगं कुर्वन्ति। भवानपि मया साकमेव ज्येष्ठः अभूत् किल। किन्तु
भवतः पुत्रः कथम् ईदृशम् अनुशासनं पालयन्ति? ओ तद्वा अहं मम पुत्रान् वाल्मीकिगुरुकुलं प्रति ग्रीष्मकालीनशिबिरे प्रेषितवान् आसम्। ओ तर्हि अहम् आगामिग्रीष्मकालपर्यन्तं प्रतीक्षां करणीयं वा? नास्ति नास्ति, शैत्यकालीनशिबिरमपि भविष्यति, तदानीं प्रेषयतु। धन्यवादः भ्राता, भूरिशः धन्यवादः। स्वागतं भगिनी।